श्री जनमंगल स्तोत्रम्। नमो नमः श्री हरये भूतिदाय दयावते भक्तिधर्मांग जाताय भक्तकल्पद्रुमाय च सुगंध पुष्पहाराद्ये सितांबरधराय च नामनामष्टोत्तरशतं चतुर्वर्गमभीप्सतां सद्यः फलप्रदं नृणां तस्य वक्ष्यामि सर्वते। अस्य श्रीजनमङ्गलाख्यस्य श्रीहर्यष्टोत्तरशतनामस्तोत्रमन्त्रस्य शतानन्दऋषिः अनुष्टुप् छन्दः धर्मनन्दनः श्रीहरिर्देवता धार्मिक इति बीजं बृहद्व्रतधर इति शक्तिः भक्तिनन्दन इति कीलकं चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। वर्णिवेशरमणीयदर्शनम् मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमेर्मुदा धर्मनन्दनमहं विचिन्तये। वासुदेवो नरनारायण प्रभु भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरि हरि कृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्व्रतधरः शुद्धो राधा कृष्णेष्टदैवतः सुतप्रियः काली भैरवाद्यति भीषणः जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्तीर्थिकार्जितः क्षमानिधि सदुन्निद्रो ध्याननिष्ठस्तपः प्रियः सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्याप्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्तिनिर्दोषो सुरगुर्वादिमोहनः अतिकारुण्यनयन भूतवात्व प्रवर्तकः महाव्रतः साधुशीलः साधुविप्रप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायणः स्वामी कालदोषनिवारकः शास्त्र व्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कोलद्विट्कलितारकः प्रकाशरूपो निर्दम्भः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिरुद्ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिः श्रुतसंश्रुतिमोचनः उदारः सहजानन्दः साध्वीधर्मप्रवर्तकः
तु कारकः पञ्चायतन सन्मानो नैष्ठिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्य प्रतिज्ञो भक्तवात्सलः अरोषणो दीर्घदर्शी षडूर्मी विजयक्षमः निरहङ्कृतिरद्रोह ऋजु सर्वोपकारकः नियामकश्चोपशमः स्थितिर्विनयवान् गुरुः अजातवैरी निर्लोभो महापुरुषात्मदः अखण्डितार्षमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूत विमोचकः पूर्णकामः सत्यवादी गुणग्राही गतस्मयः सदाचार प्रियतरः पुण्यश्रवण कीर्तनः सर्वमंगल सद्रूप नाना गुण विचेष्टितः इत्येतत् परमं स्तोत्रं जनमंगल संहितं यः पठेत् तेन पठितं भवेद्वे सर्वमंगलम् यः पठेत् शृणुयाद् भक्त्या त्रिकालं श्रावयेत् च वा एतत्तस्य तु पापानि नश्येयुः किल सर्वशः एतत् संसेवमानानां पुरुषार्थ चतुष्टये दुर्लभं नास्ति किमपि हरिकृष्ण प्रसादतः प्रेत पिशाचानां दाकिनी ब्रह्म राक्षसां योगिनीनां तथा बाल ग्रहादीनां उपद्रवः अभिचारो रिपुकृतो रोगश्चान्योऽप्युपद्रवः अयुतावर्तनादस्य नश्यत्येव न संशयः दशावृत्या प्रतिदिनम् अस्याभीष्टं सुखं भवेत् गृहिभिस्त्यागिभिश्चापि पठनीयमिदं ततः इति श्रीशतानन्दमुनिविरचितं श्रीजनमङ्गलाख्यम् श्रीहर्यष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। अगर ये वीडियो आपको पसंद आया हो तो लाइक करें और शेयर करना मत भूलिए। सब्सक्राइब करें सरदार कथा चैनल को और बेल आइकॉन पर क्लिक करना मत भूलिए लेटेस्ट वीडियो सबसे पहले पाने के लिए।